ओम श्री गुरुभ्यो नमः। हरिः ओम। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रम् राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं प्रथमं दशकं श्रीभगवन्महिमानुवर्णनम्। तान्त्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। एवं दुर्लभ्य वस्तून्यपि सुलभतया हस्तलब्धे यतन्यत् तन्वा वाचा धिया वा भजति बदजनः क्षुद्रतैव स्फुटेयम्। एते तावत् त्वयन्तो स्थिरतरमनसा विश्वपीठापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्त्वय्यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्तेव पुरुति बहुशः श्रूयते व्यासवाक्यम् तत्स्वच्छत्वादिदच्छादितपरसुखचिद्गर्भनिभासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्तावलि सुभगतमे निर्मल ब्रह्मसिन्धौ कल्नोलुल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलत्वं सकल इति वचत्वत्कला स्वेव भूमन् निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीनाः प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा ददासि स्वमहिमविभवा कुण्ठवैकुण्ठरूपम् तत्ते प्रत्यग्रधाराधर ललितकला यावली केलिकारं लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मी निःशङ्कलीला निलयनममृतस्यन्दसन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ कष्टाते सृष्टिचेष्टा बहुतर भवकेधावः जीवपाजाम् इत्येवं पूर्वमालोचितमचितमया नैव मद्याभिजाने नो चे जीवा कथौ वा मधुरतरमित्वं त्वत्त्वपुश्चिद्रसार्धम् नेत्रैः श्रोत्रैः शपीत्वा परमरससुधाम्बोधिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानपि अर्थान् कामान् चष्ट्रं वितरति परमानन्द सान्द्राङ्गदिञ्च इत्तन्निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रन्तं चक्रवाटी द्रुममभिलषति व्यक्तमत्थिव्रजोऽयम् कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वो विशेषात् ऐश्वर्यादीशतेन्ये जगति परजने स्वात्मनोऽपीश्वरत्वम् त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतना स्फीतभाग्याः त्वं चात्मा राम एवेततुलगुणगणाधार शौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां
तेजस्संहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्री अखिल विदसि न क्वापि ते सङ्गवार्ता तद्वातागारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि इति श्रीमन्नारायणीये श्रीभगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ द्वितीयं दशकं श्रीभगवद्रूपवर्णनम् सूर्यस्पर्धिकिरीटमूर्ध्वतिलकप्रोद्भासि फालान्तरम् कारुण्याकुलनेत्रमात्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगम् कण्ठोज्ज्वलत्कौस्तुभम् त्वद्रूपौ वनमाल्यहारपटलः श्रीवत्सदीप्रं भजे केयूराङ्गतकङ्कणोतममहारत्नाङ्गुलीयाङ्कितः श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारिपङ्केरुहां काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदामूर्तिं तवातिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योदरतोऽपि सुन्दरतरं त्वद्रूपम् आश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तत्तादृं मथुरात्मकं तव वपुः सम्प्राप्य सम्पन्मये सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तेष्वपि तेनास्यावत कष्टमच्युत विभो त्वद्रूपमानोऽन्यक प्रेम स्थैर्यमयाद चापलबला चापल्य वार्तोदभूत् लक्ष्मी सावकरामनीयकहृतैवेयं परेष्वस्तिरे तस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यानगुणानुकीर्तनरसा सक्ता हि भक्ता जनाः ते स्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा एवं भूतमनोन्यता न वसुधा निष्यन्दसन्दोहनम् त्वद्रूपौ परचिद्रसायनमयं चेतोहरं शृण्वताम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्घकम् व्यासिञ्चत्यपि शीतबाष्पविसरैरानन्दमुच्छोद्भवैः एवं भूतदया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमया भृशोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तेर्निश्रममेव विश्वपुरुषै लभ्यारमावल्लभ निष्कामं नियतस्वधर्मचरणं यत्कर्मयोगाभिधम् तद्दूरेत्य फलै यदौपनिषदज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्मात् विभो त्वत्प्रेमात्मक भक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलान्याश्चर्य निर्यन्मलाः बोधे भक्तिपते तवाप्युचिततामायान्ति किं तावता क्लिष्ट्वा तर्कपथे परं तव वपुः ब्रह्माख्यमन्ये पुनः चित्तादत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतजरे निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्यै विभो सैवास्तु मे त्वत्पद प्रेम प्रौढिरसार्द्रता द्रुततरं वातालयाधीश्वर इति श्रीमन्नारायणीये श्रीभगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थना च
पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्ता त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गतक्लिष्टं कष्टं तव चरणसेवारसबरेऽप्यनासक्तं चित्तं भवति पदविष्णो कुरुदयाम् भवत्पादाम्भोज स्मरन रसिको नाम निवहान् अहङ्गायं गायं कुहचन विवत्स्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यन्तनुभृताम् मदीयक्लेशौघ प्रशमनदशा नाम कियती न के लोकेऽस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता वितथते मुनिप्रौढारूढा जगति खलु गूढात्मकतयः भवत्पादाम्भोज स्मरण विरजो नारदमुखाः चरन्ति शस्वैरं सतत परिनिर्भात परचित् सदानन्दाद्वैत प्रसर परिमग्नाः किमपरम् भवद्भक्तिस्फीता भवतु मम सैव प्रशमये अशेषक्लेशौघं न खलु हृदि सन्देहकनिका न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः भवेन्मिथ्यारथ्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्थाव प्रमुखमधुरा त्वद्गुणरसा किमप्यारूढा चेदखिलपरितापप्रशमनी पुनः शान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मं द्रुतरसं भवक्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रपूधाधिव्याधिप्रसवचलिते मामकहृदि त्वदीयं तद्रूपं परमरसचिद्रूपमुदीयात् उदञ्चत्रोमाचो गलितबहुहर्षाशु निवहः यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूत् वरदगत भारं प्रशमयन् भवद्भक्तो तं सं जडिति कुरु मां सदमन किमुक्तैर्भूयोभिः तव हि करुणाया वदुदया अहं तावद्देव प्रहितविविधार्थ प्रलपितः पुरः क्लुप्ते पादे वरद तव नेष्यामि दिवसान् यथा शक्तिव्यक्तं नतिनुति निषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थना चेति तृतीयं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ चतुर्थं दशकम् योगवर्णनं योगसिद्धिवर्णनं च कल्यतां मम कुरुष्व तावती कल्यते भवदुपासनैह्यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम् ब्रह्मचर्यदुडधादिभिर्यमय्याप्लवादिनियमैष पाविताः कुर्महे दुठममी सुखासनं पङ्कजात्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि वशयादथापहृत्या स्महे भवदुपासनोन्मुखाः अस्फुटे वपुषिते प्रयत्नतः धारये मधिशना मुहुर्मुहुः तेन भक्तिरसमन्तराद्रतामुद्वहेम भवदङ्घ्रिचिन्तकाः अस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरता स्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीमुन्मिषन् मधुरताहृतात्मनाम् सान्द्रमोदरसरूपमातरं ब्रह्मरूपमयि तेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणादिकम्
इत्थमभ्यसन निर्भरो लस त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजये तु यः पुनर्मङ्क्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यजु सुषुम्नया शनैः लिङ्गतेऽहमपि सन्त्यजन्नतः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करनैर्निरीयते अग्निवासरवलक्षपक्षकैरुत्तरायणजुषा च दैवतैः प्रापितोरविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोत्तमहरालये यदा शेषवक्त्रदहनोष्मनाद्यते ईयते भवदुपाश्रयस्तदा वेदसः पदमतः पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलययेति मुक्तवान् स्वेच्छया खलु पुरापि मुच्यते संविविध्य जगदण्डमोजसा तस्य चक्षुतिपयो महो निलत्यो महत्प्रकृतिसप्तकावृतीः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतौ विभो अच्छिरादिगतिमीदृशी व्रजन् विच्युतन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयानुच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ पञ्चमं दशकं विराट् पुरुषोत्पत्तिवर्णनम् व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायालयम् नो मृत्युश्च तथामृतं च समभूत् नाप्नो न रात्रे स्थितिः तत्रैकत्वमशुष्यताः किल परानन्दप्रकाशात्मना कालः कर्म गुणाश जीवनिवः विश्वं च कार्यौ विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषानैव वदन्त्य सत्त्वमयि भोः शक्त्यात्मना तिष्ठता नो चेत् किं गगनः प्रसूनसदृशां भूयो भवेत् सम्भवः एवं च द्विपराधकालविगता वीक्षांसि सृक्षात्मिकाम् बिभ्राणे त्वयि चुक्षुभे त्रिभुवने भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विददुत्तस्या सहायक्रियाम् माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता सञ्चोदितच्छ स्वयं माया सा खलु बुद्धितत्त्वमसृजतासौ महानुच्यते तत्रासौ त्रिगुणोत्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमेतुद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहन् तत्त्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैतमोति बहुलं विष्णो भवत्प्रेरणात् सोऽयं च त्रिगुणक्रमा त्रिविधतामासाद्य वैकारिको भूयस्तैजसतामसा विधि भवन्नादेन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वाताकपाश्यश्विनो वह्नीन्द्राच्युतमित्रकान् विदुभिति श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितम् तच्छान्तः करनौ विभो तव बला सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणः तत्तामशांशात् पुनः तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाव्योम ततः स सज्जित विभो स्पश्यन्ततो मारुतम् तस्माद्रूपमतो महोत्तचरसं तोयं च गन्धं महीम् एवं माधव पूर्वकलनादात्याद्य धर्मान्वितम् भूतग्राममिवं त्वमेव भगवन् प्राकाशयत्तामसात् एते भूतगणा तथेन्द्रियगणा देवाश जाता पृथक्
नोषे कुर्भुवनाण्ड निर्मितविधौ देवैरमीभिस्तदा त्वन्नानाविधसूक्तिभेनुतगुण तत्त्वान्यमुन्याविशम् चेष्टाशक्तिमुदीर्यधा निक्तानि घटयन् हैरण्यमण्डं यथाः अण्डं तत्खलु पूर्वसृष्टसलिले अतष्टत्सहस्रं समाः निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपौ विराडाह्वयम् साहस्रैः करपादमूर्धनिवहैः निःशेषजीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट् पुरुषोत्पत्तिवर्णनं नाम पञ्चमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ षष्ठं दशकं विराट् देहस्य जगदात्मत्ववर्णनम् एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलौ वदन्ति पादोपदेशमपि देवरसातळन्ते गुल्पद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलौ वितलातले द्वे श्रोणीतलं जगनमम्बरमङ्घनाभिः वक्षस्य शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तुफालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यै निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशवगना तव केशपाशाः उल्लासि चिल्लियुगलं द्रुहिणस्य गेहं पक्ष्मानि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽश्वयुगलं तव नासिके द्वे लोभत्रपे च भगवन्नधरोत्तरोष्टौ तारागना शरदना शमनशतंश्रा मायाविलासहसितं श्वसितं समीरो जिह्वाजलं वचनमीश शकुन्तपङ्क्तिः सिद्धादयस्वरगनां खरन्द्रमग्निः देवाभुजासनयुगं तव धर्मदेवः पृष्टं त्वधर्मैह वे इह देव मनः सुधांशु अव्यक्तमेव हृदयाम भुजमम्भुजाक्ष कुक्षिः समुद्रनिवहावसनं तु सन्धे शेफः प्रजाप्रतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोर्नखास्ते हस्त्युष्ट्रसैन्धवमुखा गमनं तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहुः चारूरुयुग्मचरणं करुणाबुद्धेते संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगणोऽस्थिकुलानि शैलाः नाट्यसरिसमुदय सरवश्यरोम जीयादिदौ वपुरनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्म भाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीये विराट् देहस्य जगदात्मत्ववर्णनं नाम षष्ठं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मकजगत् रूपेण जातः पुनः
तस्योऽधं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकम् यो भूत्स्फीतरजो विकारविकसन्नानास्य शुक्षारसः सोऽयो विश्वविसर्गदत्तहृदयः सम्पश्य मनः स्वयम् बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत्त्वं जगतां पतेतपतपेदेवं हि वैहायसी वाणीमेनमशुश्रवश्रुतिसुखां कुर्वं तव प्रेरणाम् कोऽसौ मामवदत् पुमानिति जला पूर्णे जगन्मण्डले दिक्षुपीक्ष्य किमप्यनीक्षितवतामाख्यार्थमुत्पश्यता दिव्यौ वश्च सहस्रमात तपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेघाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगत्प्यो बहिः शोकक्रोधविमोहसात्वसमुखा भावा सुदूरङ्गताः सान्त्रानन्दचरी च यत्र परमः ज्योतिः प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमनिश्यामा वदा तत्पुरुषो नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथाविदोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमलं वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरपि वृता विद्युल्लता तुल्यया विश्वोन्मादन हृद्य गात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुज सौरभैक कुतुका लक्ष्मी स्वयल्लक्ष्यते यस्मिन् विस्मयनीय दिव्य विभवान् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितम् भास्वत्कोटिलसत्किरीटकटकाद्याकल्पदी प्राकृति श्रीवत्साङ्कितमातकौस्तुभमनिच्छायारुणङ्कारणम् विश्वेशान्तव रूपमैक्षितविदित्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्दहसितस्यन्दप्रसन्नाननम् राजत्कम्बुगदारि पङ्कजदर श्रीमद्भुजामण्डलम् स्रष्टुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासये दृष्ट्वा सम्भृत सम्भ्रमः कमलभूत् त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानन्तदापादय द्वैताद्वैत्य भवत्स्वरूप परमिताचष्टतं त्वां भजे आताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिः बन्धोऽपि सञ्जायते इत्याभाष गिरं प्रतोष नितरां तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयः स भगवन्नुल्लासयोल्लाघताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृत प्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्त्वत्तयेवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्यहानितावन्मिताशुरजनीर्बहुशो निनाय निद्रात्यसौ द्वैनिलीय समं स्वशिष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादुषां पुनः मृगकृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्रह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमासि तदा विसृष्टिः पञ्चाशदब्दमधुना स्वयरोदरूपम् एकं परादमतिवृत्य हि वर्तते सौ तत्रात्यरातिजनितान् कथयामि भूमन् पश्चादिनावतरणे च भवद्विलासान्
दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामत्वयि सन्निलिल्ये जगन्ति च त्वच्छठरं समीयुः तदेदमेकार्नवमास विश्वम् तवैव वेशे फणिराजशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाक्षशक्तिं प्रलयावसाने प्रबोधयेत्यादिशताखिलादौ त्वया प्रसुप्तं परिसुप्तशक्तिः व्रजेन तत्राखिलजीवधाम्ना चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाकशक्ति प्रथम प्रबुद्धा प्रबोधयत्वा किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु ददात दृष्टिम् ततस्त्वदीया दैनाभिरन्ध्रादुदञ्चितं किञ्चन दिव्यपद्मम् निलीन निःशेष पदार्थमाला संक्षेप रूपं मुकुलायमानम् तदेतदम्बोरुह कुट्मलन्ते कलेबरातो यपते प्ररूढम् बहिर्निरीतं परितस्फुरद्भिः स्वधामभिध्वान् तमलं न्यकृन्तत् सम्फुल्लपत्रे नितरा विचित्रे तस्मिन् भवदीर्यतु ते सरोचे सपद्मजन्मा विधिरा विरासी स्वयं प्रबुद्धा किल वेदराशिः अस्मिन् परात्मन् अनुपात्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धि वातालयवास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ नवमं दशकं जगत्सृष्टिवर्णनम् स्थितस्य कमलोद्भव तव हि नाभिपङ्केरुहे कुतस्विदितमम्बुधौदितमित्यनालोकयन् तदीक्षण कुतूहला प्रतिदिशं विवृत्ताननः चतुर्वदनतामकाद् विकसदष्टदृष्ट्यम्बुजाम् महार्णवविघूर्णितं कमलमेव तत्केवलम् विलोक्य तदुपाश्रयन् तव तनुं तु नालोकयन् कयेष कमलोधरे महति निस्सहायो ह्यहं कुतः स्विदितमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेदिति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरुद्धवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेभरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिशन्न एकाग्रधीः समाधिबलमादधे भवदनुग्रहय्याग्रही शतेन परिवत्सरै दृढसमाधिबन्धोल्लस प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टशरमद्भुतं तव हि रूपमन्तदृशा व्यचष्टपरिदुष्टदीर्भुजगभोगभागाश्रयम् किरीटमकुटोल्लसत्कटकहारकेयूरयुग्मनीस्फुरितमेखलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभं गलतलोल्लसत्कौस्तुभम् वपुस्तदै भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शित प्रचुर वैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्यादृशोः कुरुष्वधियमाशु मे भुवन निर्मितौ कर्मठाम् इति द्रुहिण वर्णित स्वगुणबं हिमा पाहि माम् लभस्व भुवनत्रयी रचन दक्षतामक्षता गृहानमदनुग्रहं कुरु तपश्च भूयो विधे भवत्खिल साधनी मयि च भक्तिरत्युत्कटेतिति उदीर्य गिरमाददा मुदित चेतसं वेधसम् शतं कृततपास्ततः स खलु दिव्य संवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष किल कम्पितं पयसि पङ्कजौ वायुना भवद्बलविजृम्भितः पवनपार्थसीपीतवान्
तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रवृते प्रजानिर्मितौ तथाविध कृपाबरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते वैकुण्ठवर्तितबलोत भवत्प्रसादातं भोजयो निरसुचत् किल जीवदेहान् अथ दशमं दशकं सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्तितबलोत भवत्प्रसादात् अम्भोजयो निरसुचत् किल जीवदेहान् स्थानूनि भूरुहमयानि तथा तिरश्याम् जातिर्मनुष्यनिवहान् अपि देवभेदान् मिथ्यागृहास्मिमतिराकविकोपभीतिः अन्यानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्धाम तामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् स सज्जमनसा सनकं सनन्दं भूयस्तनासनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवानीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरुपदानि च हा विरिञ्चेत्यादौ रुरोद किल तेन स रुद्रनामा एकादशावयतया च विभिन्नरूपं रुद्रौ विधाय दयिता वनिता च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रनुन्नः प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घः सम्पूर्यमान भुवनत्रयभीतचेताः मामा प्रजा सुजतप शरमङ्गलायेत्याचष्टतं कमलभूर्भवतीरितात्मा तस्यात सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुष्टवसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन् तखर्दमञ्च वाणी विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधिसैत्तैः सनकदक्ष मुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराणनिवहान् अपि सर्वविद्याः कुर्वन् निजाननगना चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तत्त्वधूव्याम् ताभ्यां च मानुषकुलानि विवर्धयं त्वं गोविन्दमारुतपुरादिपरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकादशं दशकं सनकादीना वैकुण्ठप्रवेशवर्णनं जय विजयशापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेधिरे मारुतमन्दिरेश
मनोन्यनैश्रेयसः काननाद्यैः अनेकवापि मणिमन्दिरैश्च अनोपमं तं भवतो निकेतन्मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिवृक्षून् भवनौ विविक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिनोऽस्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सा पितचारुबाहुः आनन्दयंस्तान् अभिराममूर्त्या प्रसाद्य गीर्भिः स्तुवतो मुनीन्द्राननन्यनाथावत पाशतौ तौ संरम्भयोगेन भवैत्रिभिर्मामुपेतमित्यातकृपं न्यगादीः त्वदीयभृत्यावत कश्यपातौ सुरारिवीरा उदितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं वृषान्यरुन्दा निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियां क्ष्मां सलिले निमज्य चचार गर्वाद् विनदन् गदावान् ततो जलेशा सदृशं भवन्तं निशम्य बभ्राम गवेशयं स्वाम् भक्तैकदृश्यः सकृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश इति श्रीमन्नारायणीये सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ द्वादशं दशकं वराहावतारवर्णनम् भूम्युद्धवर्णनं च स्वायम्भुवो मनुरथो जनशर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्ना स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मयि अवनीनि मग्नास्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेव कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्तीत् हा हा विभो जलमहं न्यपिबं पुरस्तादद्यापि मज्जति मही किमहं करोमि इत्तन्त्वदङ्घ्रयुगलं शरणैगतोऽस्य नासापुटा समभवः शिशुकोलरूपी अङ्गुष्टमात्रवपुरुत्पतितः पुरस्ताद् भूयोत कुम्भिसदृशः समजृम्भता त्वम् अभ्रे तदा विधमुदीक्ष भवन्तमुच्चैः विस्मेरतां विधिरगा सहसूनुविश्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटा किमु भवेदजितस्य माया इत्थौ विचिन्तयदिथा तरिशैलमात्रः सद्यो भवन् किल जगर्जितघोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्थिता शमुनयो नुनुबुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिनद्य भूयः तोयाशयं विपुलमूतिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरमाङ्मुखघोरगोनः तूर्णप्रदीर्णजलदः परिघूर्णदक्षिणा स्तोत्रून्मुनिशिशिरयन्नवतेरितस्त्वम् अन्तर्जलन्तदनुसङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलं खलुषोर्मिमालम् आविश्य भीषणरवे नरसातलस्थान् आकम्पयन् वसुमतीमगवेषयस्त्वम् दृष्ट्वा तदैत्यहतकेन रसातलान्ते संवेशितां झटिति कूटकिटिर्विभो त्वम् आपातुकान विगनय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधा मदथा सलीलम् अभ्युद्धरन्नथ धरान् दशनाग्रलग्नमुस्ताङ्कुराङ्कितैव दिकपीवरात्मा उद्धूतघोरसलिले जलधेरुतञ्चन् क्रीडावराहवपुरीश्वर पाहि लोकात् इति श्रीमन्नारायणीये
वराहावतारवर्णनं भूम्युद्धवर्णनं चेति द्वादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ त्रयोदशं दशकं हिरण्याक्षवदवर्णनम् हिरण्याक्षं तावत् वरद भवदन्वेषणपरं चरन्तं सांवर्ते पयसि निजजङ्घपरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरूचे नन्दन् दनुजमपि निन्दं स्तव बलम् समायावी विष्णुः हरति भवदीया वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगतितः न तन्क्वासौ क्वासा विदितमुनिना दर्शितपथः भवन्तं सम्प्राप धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृगैरिह सन्तं बहुतरैः दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसवमुथयुङ्क्था वृदविधौ गदापानौ दैत्येतोऽपि हि गृहीतोन्नतगदो नियुद्धेन क्रीडन् खटखटरवोद्घुष्टवियता रनालोकौत्सुक्यान् मिलति सुरसङ्खेतुतमम् निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मध्ये तस्मिन् तव खलु गदायादिति भुवो गताघाता भूमौ जडिति पतितायामहबोः मृदुस्मेराय त्वं दनुजकुलनिर्मूलनचनं महाचक्रं स्मृत्वा करभुविददानोरुचिषे ततः शूलङ्काल प्रतिवर्षि दैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या सकलु विदुतं त्वां समतनोत् गलन्माये माया त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिषु कनलवनिपातेन विधुते ततो माया चक्रे विततघनरोषान्धमनसं मुष्टिः बृहतिभिरभिघ्नन्दमसुरं कराग्रेण स्वेन श्रवणपदमूलेन रवथीः महाकायः सोऽयं तव करसरोजप्रमथितो गलद्रक्तो वक्त्रादपददुषुभिश्लाघितहतिः तदा त्वामुद्धाम प्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्त्राभिः स्तुतिभिरनुवन्नत्वरतनुम् त्वयिच्छन्दो रोमस्वपि कुशगनचक्षुषि घृतं चतुर्होतारोङ्घ्रौ सृगपि वदने चोदरयिडा ग्रहाजिह्वायान्ते परपुरुषकन्ये च चमसा विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिः तव न मुखरे मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वदुष्ण्यं सम्प्राप्तः सुखरसविहारी मथुरिपो निरुन्ध्यारोगं मे सकलमपि वाताल्लयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृततावकाङ्घ्रयुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तरायहीनं चरितन्ते कथयन् सुखं निनाय समये खलु तद्र कर्धमाख्यो द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवं त्वामयुतं समाशिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलि सरोजपानिपद्मं हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्री दयितान्न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या
गुणवत्या सुतया च देवहूत्या भवदीरित नारदोपदिष्टः समगात् कद्दममागति प्रतीक्षम् मनुनो बहुतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्या दृढशुश्रूषणया ददौ प्रसादम् स पुनस्त्वदुपासन प्रभावा दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथव्यतीत्यसोऽयम् नवकन्या समवाप्य धन्यरूपाः वनमानसमुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तृगिराभवन्निषेवा निरतायामथ देव देवहूत्यां कपिलत्वमजायथा जनाना प्रथयिष्यन् परमात्मतत्त्वविद्यां वनमेषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ पञ्चमं दशकं कपिलोपदेशः मतिरिह गुणसक्ता बन्धकुत्थेषु सक्ता त्वमृतुकृतुबरुन्धे भक्तियोगस्तु सक्तिम् महदनुकमलभ्या भक्तिरेवातुरसाध्या कपिलतनुरिति त्वं देवभूत्यै न्यगातीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हुतपितसाक्षी पूरुषः पञ्चविंशः इति विदितविभागो मुच्यते स्वप्रकृत्या कपिलतनुरिति त्वं देवहूत्यै न्यगातीः प्रकृतिगतगुणौघैर्नाज्यते पूरुषोऽयं यदिदु सजति तस्यां तद्गुणास्तं भजेरन् मधुरभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यै न्यगातीः विमलमतिरुपातैरासनाध्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्गम् रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यै न्यगातीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मैसूरसरितोख प्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै न्यगातीः अहह बहुलहिंसा सञ्चितार्थै कुटुम्बम् प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशति हि गृहसक्तो यातनामय्य भक्तः कपिलतनुरिति त्वं देवहूत्यै न्यगातीः युवति जठरकिह्नो जातभौतोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यम् पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगातीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाथोपगामी मयि निहितमकामं कर्म तूदक्पदार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगातीः इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्राकुदीच्यां परम किमु बहूत्या त्वत्पदाम्भोज भक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदति खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपाधत् स्वभक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशन्नाम पञ्चदशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च दक्षोभिरिञ्चतनयोत्थमनोत्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः
धर्मे त्रयोदश ददौ पितृषु स्वदाञ्च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तम् नारायणं नरसखं महितानुभावम् यज्जन्मनि प्रमुदिता कृततूर्यघोषाः पुष्पोत्करान् प्रबभुषुर्नुनुवुः सुरौघाः दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपःसमराभिलव्यैः पर्याय निर्मिततपसमरो भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मम् त्वं भ्रातृमान् बदरिकाश्रममध्यवासीः शक्रोत ते शमतपो बलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघाय मारम् कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षवशिकैर्विकसद्विलासैः विध्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वया स जगते मृदुहासभाजा भीत्यालमङ्गजवसन्तसुराङ्गनावोः भीत्यालमङ्गजवसन्तसुराङ्गनाहो मन्मानसन्त्विह त्वमिति ब्रुवानः तौ विस्मयेन परितस्तुवतामथैषां प्रादर्शयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तां त्वया च जहृस्त्रपयैव सर्वस्वर्वासि गर्वशमनीं पुनरूर्वशीं ताम् दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलो जनिभवन् महिमावमर्षात् एवं प्रशान्तरमणीयतरावतारा त्वद्दोदिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरतिलालनया रजोन्दः नात्यादुत त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धस भवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुताव्यमानीत् क्रुद्धेशमादितसमकः स तु कृत्तशीर्षः देवप्रसादितः रादतलब्धजीवः त्वत्पूरितः क्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश इति श्रीमन्नारायणीये नरनारायणावतारवर्णनम् दक्षयागवर्णनं चेति षोडशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ सप्तदशं दशकं ध्रुवचरितवर्णनम् उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामपीष्टा अन्या सुनीतिरिति भक्तृरनादृता सा त्वामेव नित्यमगतिः शरणं गताभूत् अङ्के पितुः सुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीति सुतोऽधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुःसन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बाम् सापि स्वकर्म गति सन्तरनाय पुंसां त्वत्पादमेव शरणं शिशवेश शंस आकर्ण्यसोऽपि भवदर्चन निश्चितात्मा मानीनिरेत्य नगरा किल पञ्चवर्षः सन्दृष्ट नारद निवेदित मन्त्रमार्गः त्वामारराध तपसा मधुखाननान्ते ताते वुषन्न हृदये नगरीं गतेन श्रीनारदेन परिसान्त्विचित्तवृत्तौ बालस्त्वदर्पितमना क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत् तपोबलनिरुच्छ्वसिते दिगन्ते देवाधितत्वमुदयत्करुणार्द्रचेताः त्वद्रूपचिद्रसनलीनमतेः पुरस्तादाविर्बभूवित विभो गरुडाधिरूढः त्वद्दर्शन प्रमद भारतरङ्गितन्तं दृग्भ्यां निमग्नमिव रूपरसायनेते तुष्टूषमानमवगम्य कपोलदेशे संस्पृष्टवानसिधरेण तथाधरेण तावत् विबोध विमलं प्रनुवन्तमेनं भाभाषता त्वम् अवगम्य तदीयभावम् राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम्
इत्योचषित्वै गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः स्ताते गते च वनमादृतराज्यभारः यक्षेण देवनिहते पुनरुत्तमेऽस्मिन् यक्षे स युद्धनिरतो विरतो मनुत्या शान्त्या प्रसन्नहृदया दनतादुपेता त्वद्भक्तिमेव सुरामवृणोन्महात्मा अन्ते भवत्पुरुषनेत विमानयातो मात्रा समं ध्रुवपदे मुदितोऽयमास्ते एवं स्वपुत्य जनपालनलोलदी त्वं वातालयाधिपनिरुन्धि ममामयुगान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ अष्टादशं दशकं पृथुचरितवर्णनम् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यशनिसुतस्तमेन नाम तद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे विहितमनावनङ्गताभूत् पापोऽपि क्षितितलपालनाय वेनः पौराधैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्नरोऽसीत् सम्प्राप्ते हि सकतनाय तापसौखे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात्खलजनुर्भीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिता दयोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथुरुदि तापसोपदिष्टैः सूतादेः परिणुत भावि भूरिवीर्यः वेनात्याकबलितसम्पदं धरित्रीम् आक्रान्तां निजधनुषा समामकाशीः भूयस्ता निजकुलमुख्यवत्सयुक्तैः देवादे समुचितचारुभाजनेषु अन्नादीनभिलषितानि यानि तानि स्वच्छन्दं सुरभितनो मधूदुहस्त्वम् आत्मा नैयजति मखै त्वयि त्रिधामन्नारब्धे शततमवाचि मेथयागे स्पर्धालुष्यतमकयेत्यनीच वेषो हृत्वाश्वन्तवतनयात् पराजितोऽभूत् देवेन्द्रं मुहुरुति वाजिनं हरन्तं वह्नौ तौ मुनिवरमण्डले जुगूषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपुमैक्षता स्वयं स्वम् तद्दत्तं वरमुपलभ्य भक्तिमेकां गङ्गा ते विहितपदः कदापि देव तत्रस्थं मुनिविहं हितानि शंसन् ऐक्षिष्ठासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकं खोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौखं प्रशमय वातगेहवासिन् इति श्रीमन्नारायणीये ऋतुचरितवर्णनं नाम अष्टादशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकोनविंशं दशकं प्राचेतसकथानुवर्णनम् पृथोस्तु नक्ता पृथुधर्मकर्मटः प्राचीनबर्हिर्युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसः सुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुस्य सृक्षा निरतस्य शासनात् भवत्तपस्या निरतादशापिते पयोनिधिं शिवमेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरम् तदा भवतीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसामुपादिशद्भक्ततमस्तवस्तवम् स्तवं जपन्तममीजलान्तरे भवन्तमासे वशतायुतं समाः भवत्सुखास्वादरसादमीश्वियान् बभूव कालो ध्रुवन्न शीघ्रता तपोभिरेषामतिमात्रवद्भिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवदात्मदाय्ययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पदकेन्द्रवागनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चितत्युदिः
प्रचेतसान्तावदयाचतामपि त्वमेव कारुण्यभराद्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवद्वसौ रुद्रनुतिश्च कामदाम् अवाप्य कान्तां तनयामहीरुहां तया रमद्वन्दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तक्षणा च मां प्रयास्यतेति न्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् कृता दहन्तो दुर्विनेन वारिताः द्रुमैष दत्तान् तनयामवाप्यतां त्वदुक्तकालं सुखिनोऽभिरेमिरे अवाप्य दक्षं च सुतं कृतात्वरः प्रचेतसो नारदलब्धया धिया अवापरानन्दपदं तथा विद्धः त्वमीशवातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम एकोनविंशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ विंशतितमं दशकं वृषभयोगेश्वरचरितवर्णनम् प्रियव्रतस्य प्रियपुत्रभूताताग्निध्रराजा दुदितो हि नाभिः त्वां दृष्ट्वा निष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्म अभीष्टुतस्तत्र मुनीश्वरैः त्वं राज्ञस्वतुल्यं सुतमध्यमानः स्वयं जनिष्येऽहमिति ब्रुवानः तिरोदधाबर्हिषि विश्वमूर्ते नाभिप्रियायामथमेरुदेव्यां त्वमंशतो भूवृषभाभिधानः अलोकसामान्यगुणप्रभावप्रभाविता शेषजनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदन्ते इन्द्रत्वदुत्कर्षकृदादमश्चाद्ववर्षनास्मिन् जनाभवर्षे यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेन व्यदथा सुवर्षम् जितेन्द्रदत्तां कमनीं जयन्तीमथोद्वहन्नात्मरताशयोऽपि अजेजनस्तत्र शतन्तनुजान् येषां क्षितीशो भरतोऽग्रजन्म न वा भवन्योगिवरानवान्ये स्वपालयन् भारतवर्षखण्डान् सैकात्वशीते तव शेषपुत्राः तपोबला भूसुरभूयमीयुः उक्त्वा सुतेभ्योत्थमुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतस्पारमहंस्य वृत्तिम् अथा जडोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचारकृत्स्नाम् महीमहीनात्मरसाभिलीनः शयुव्रतङ्गो मृगकाकचर्यां चिरञ्चरन्नाप्य परं स्वरूपं दवाहृताङ्गः कुटकाचले त्वं तापान् ममापा कुरुवातनाथ इति श्रीमन्नारायणीये ऋषभयोगीश्वरचरितवर्णनं नाम विंशतितमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकविंशतितमं दशकं जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनम् मध्योद्भवे भुवैलावृतनाम्नि वर्षे गौरी प्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानं सङ्कर्षणात्मकमथीश्वर संश्रये त्वाम् भद्राशनाम कैलावृतपूर्ववर्षे भद्रश्रवोभिऋषिभिः परिणूयमानम् कल्पान्तकूटनिगमोद्धरणप्रवीणम् ध्यायामि देवहयशीषतनुं भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदन्नरहरिं भगवन् भवन्तम् वर्षे प्रतीचि ललितात्मनिकेतुमाले लीला विशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमानं तस्याः प्रियायुद्धतकामतनुं भजे त्वाम् रम्येऽप्युदीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमानम् भक्तैकवत्सल मम सुरहृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षे हिरण्मय समाह्वयमौतराहम् आसीनमधृतिकर्मटकामठाङ्गम् संसेवते पितृगणप्रवरोर्यमायम् तन्तां भजामि
तं त्वां भजामि भगवन् फलचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रेयाधरण्या संसेवितो महितमन्त्रनुतिः प्रपेतैः तं श्राङ्गकृष्टघनपृष्ठगरिष्ठवर्ष्म त्वं पाहि विज्ञनुतयज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्य मानः आकल्पकालमिह साधु जनाभिरक्षी नारायणो नरसखः परिपाहि भूमन् प्लाक्षेकरूपमैशाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामनिबन्धि रूपम् क्रौञ्चेन्दुरूपमतवायुमयं च शाके त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः सर्वै ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वपि कल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुचिनरकं मम सिन्धुशायिन् पातालमूलभुविशेषतलं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षम् नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ इति श्रीमन्नारायणीये जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनं नाम एकविंशतितमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ द्वाविंशतितमं दशकम् अजामिलोपाख्यानम् अजामिलो नाम महीसुरः पुराचरन् विभो धर्मपथान् गृहाश्रमी गुरोर्गिराकाननमेत्य दृष्टवान् सुदृष्टशीलां कुलटामदाकुलां स्वतः प्रशान्तोऽपि तथा हृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः दधौ भवन्नामयुते सुते रतिम् समृत्युकाले यमराज किङ्करान् भयङ्करान् स्त्रीन् अभिलक्षयन् भिया पुरामनाक्त्वत् स्मृतिवासना बलात् जुहावनारायण नामकं सुतम् दुराशयस्यापि तदा त्वनिर्गत त्वदीयनामाक्षरमात्र वैभवात् पुरोभिपेतुर्भवदीय पार्षदाः चतुर्भुजाः पीतपटा मनोहराः अमुञ्च सम्पाश विकर्षतो भटान् विमुञ्चते त्यारुदुर्फलादमी निवारितास्ते च भवज्जनैस्तदा तदीय पापन् निखिलन्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि वो दण्डन च कृतेऽपि वो दण्डनमस्ति पण्डिताः स निष्कृतिः केउ विदिता भवादृशामिति प्रभो त्वत्पुरुषा भवाशिरे श्रुतिस्मृतिभ्यः विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति द्वयीमिति प्रभो त्वत्पुरुषा भवाशिरे अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीनाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा भवाशिरे नुनाम बुद्ध्यापि मुकुन्दकीर्तनं दहत्यघौघान् महिमास्य तादृशः यथाग्निरेधांसि यतौषधङ्गदानिति प्रभो त्वत्पुरुषा भवाशिरे इतीरितैर्याम्य भटैरपाश्रुते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यान् शिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतूपाख्यानं च प्राचेतस्तु भगवन्नपरो हि दक्षः त्वत्सेवनो व्यधितसर्गविवृद्धिकामः आविर्बभूवि तदा लसदष्टबाहुः तस्मै वरं दधिततां च वधूमसिग्नीं तस्यात्मजा त्वयितमेष पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापं भक्तोत्तम सुषिरनुग्रहमेव मेने
षष्ट्या ततो दुहितृभिसृजतः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमया पयदिन्द्रमाझौ देवत्वदीयमहिमा खलु सर्वचैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैक पुत्रमत तत्र हते सपत्नी सङ्खैरमुह्यदवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदश्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदक्षणविदौ नृपतिन्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सहि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन् वभजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीष्णारूपेण वद्धनुति सिद्धकनावृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधात् त्वद्भक्तमौलिरतसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापयन् गुणगणन् तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रनुन्नो नूनं सरूप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्खजारिम् तं शङ्करं परिहसन् उमयाभिषेपे निःसम्भ्रमत्वमयाचितशापमोक्षो वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनै समरे विचित्रं शत्रोरपि भ्रममपास्य गतः पतन्ते त्वत्सेवनेन दितिरिन्द्रवदोद्यतापि तान् प्रत्युतेन्द्र सुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेव तत्तादृशत्वमवमां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतूपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते।